अस्य वनदुर्गा मन्त्रस्य एकः उपनिषद् वर्तते। सम्पूर्णम् उपनिषद् एव वनदुर्गोपनिषद् इति नामधेयः उपनिषद् वर्तते। तत्र अस्याः देवतायाः पूजा सपर्या इत्यादीनां महत् आकरः विस्तरः वर्तते। अत्र केवलं दिङ्मात्रम् अत्र भगवत्याः मनोः पूर्वम् अस्य मनो उद्धारः पुरा कृतं। तद्भवति यथा उत्तिष्ठ पुरुष किं स्वपिषि भयं मे समुपस्थितं यदि शक्यम अशक्यं वा तन्मे भगवति शमय स्वाहा। अत्र उत्तिष्ठ पुरुषि किं स्वपिषि पुरुषि इति पुरुषस्य स्त्री पुरुषिका पुरुषी इति भवति। यदानीं भगवत्याः आरभट्याः कीर्तनं भवति तत्र पुरुषी इति पदेन सम्बुध्यते। उत्तिष्ठपुरुषी अत्र कुण्डलिन्याः भगवत्याः अपि अनेन मन्त्रेण जागरणं भवति इति भङ्ग्या सूच्यते। यदबोधादितं भाति यदबोधाद् विनिवर्तते। इदं विश्वप्रपञ्चं यस्य अबोधात् यस्य यावत् न प्रबुध्यते स्वात्मभेदेन अभ्युपगतिरेव अत्र प्रबोधः। तत्सम्पादयित्री ब्रह्मविद्यात्मिका भगवती कुण्डलिनी भवति। तया यदानीं प्रबुध्यते तस्याः प्रबुद्धायां जगतः अप्रपञ्चस्य प्रशमः भवति। यदबोधादिदं भाति यदबोधाद् विनिवर्तते। यद्बोधाद् विनिवर्तते प्रपञ्चस्य निवृत्तिर्भवति। यद्बोधात् यदबोधादिदं भाति। यदानीम् अबोधः स्वपिषि यदानीं भगवती कुण्डलिनी यद्वा दुर्गाम्बिका स्वपिषि अर्थात स्वयं यदानीं ब्रह्मविद्या यदानीं स्वयं स्वपिति तदानीं विश्वप्रपञ्चस्य प्रतीतिर्भवति। यतो हि विश्वे संसृतिभीतिः भयेषु अधिकतमा भीतिः वर्तते। अत एव उत्तिष्ठपुरुष किं स्वपिषि ये उपालम्बनपूर्वकं भगवत्याः जागरणार्थम् अत्र अस्य मन्त्रस्य उद्धार अर्थात् विनियोगः भवति। अस्य मन्त्रस्य ये किं षडङ्गादिन्यासः और ऋषि छन्दः देवता इत्यादीनां कीर्तनं कृते सति तदनन्तरं त्रिगुणात्मिकाया भगवत्याः ध्यानम् आसीत्। सतोगुणे सत्त्वप्रधाना श्वेतवर्णा हैमा भाव। हैम इति पदेन श्वेतवर्णम् अपि गृह्यते, क्वचित् हैमाभा इति पदेन हिमसदृशं तुषारसदृशं श्वेतवर्णम् इत्यपि गृह्यते। तो अस्य विस्तरः यः अस्माभिरधीतम्। अद्य जप हवन इत्यादि प्रसङ्गः वर्तते। अच्छा, अत्र तामसे होमे भगवत्याः सर्पेण वेष्टितं रूपं ध्यायते। एवं तामसम् अर्थात उग्रं शत्रुआदि निग्रहार्थम् असुरादि निग्रहार्थं यत् भगवत्या उग्रं रूपम् आसादितं तस्य ध्यानपूर्वकम् अस्य मन्त्रस्य जपः विधीयते। तत्र प्रोक्तं व्याघ्रत्वक् परिधाना सर्वाभरणान्विता त्रिनेत्रा च अहिकलित नीलकुञ्जित कुन्तल विलसत् किरीट शशिशकला। अहिकलित नीलकुञ्चित कुञ्चित यदा ये नार्यः वेणीनिबन्धनं भवति तद्वत् भगवत्याः तामसरूपस्य वेणीनिबन्धनं भवति। जटास्वनन्तः सवयोषतक्षकः एवं एकः तारा उपनिषत् इति नामधेयः वर्तते। तत्र भगवत्या यस्य पूर्वम् एकं ध्यानम् आसीत् त्वरिताम्बिकायाः शरीरे ब्राह्मण क्षत्रिय वैश्यनागानां शूद्रनागानां ये तत्तत्स्थानेषु अवस्थितिरभवत्। जटास्वनन्तः शवयोश्च तक्षकः
सशंखपालः किल कंकणे मतः। एवं नागानां तत्र ध्यानं क्रियते। सर्पं यवलय सर्पमय वलय नूपुरकांति केयूरहार सम्मिन्ना सुरदितिजा भय भयदा ध्याया ध्येया कात्यायनी प्रयोगविधौ। अत्र प्रयोगः इति क्रूरकर्म प्रयोगः क्रूरकर्मसु भगवत्याः एवं विधं रूपं ध्यायेत इति प्रपञ्चसारकारः। संयतचित्तो लक्ष्यचतुष्कं जप्त्वा। अत्र हेमः हेमप्रख्या इत्यादीनां तत्र स्पष्टमेव सर्वम् अतैव विवरणकारेण बहु विस्तरः न कृतं। केवलम् अत्र सुरदिदिजा भय संयतचित्तो लक्ष्यचतुष्कं जप्त्वा पुनेत् दशांशेन। चतुर्लक्ष जपं विधाय तस्य दशांशं 40,000 होमं कुर्यात्। व्रीहि तिलाज्य हविर्भिः सम्यक् संचिन्त्य भगवती मनले अनले भगवतीं संचिन्तयन् यदानीं होमादिकं क्रियते तत्र अनलात्मिका भगवती स्वयमेव वर्तते। विप्राणाम् अनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे इति अन्यत्र ध्यानश्लोके वर्तते। अनलात्मिकां तां भजेतु। अनलात्मिकाम् अनलयोः ज्वालासु ज्वालायाः मध्ये भगवतीं दुर्गाम्बिकां विशेषतया वनदुर्गाम्बिकां ध्यायमानाः व्रीहि तिल आज्य हविर्भिः सम्यक् पुनेत। तत्र होम इत्यादि भगवती मनले पीठे पूर्व प्रोक्तैः पूज्याङ्गैः शक्तिभिस्तथाष्टाभिः। अत्र सर्वादौ पूजनं भवति, तदनन्तरं जपः, तदनन्तरं भवति तर्पणं मार्जनं ब्राह्मणभोजनं। षडङ्गोपासना पक्षे प्रथमः जपः होमः जपो होमस्तर्वणं च मार्जनं विप्रभोजनं दीपदानम्। एवं अनेन क्रमेण षडङ्गोपासना भवति। अनया रीत्या भगवत्याः साधनं कुर्यात्। और तत्र होम इत्यस्य अङ्गभूताः भवति मंत्र विग्रह ये यंत्र विग्रहादौ पूजनम्। तत्र पीठे पूर्व प्रोक्ते पूज्याङ्गैः शशिभिस्तथाष्टाभिः अष्टायुधैश्च मातृभिर् आशेषैः नमश एव दुर्गेय। इयं दुर्गा भगवती अष्टायुधा मातृभिः अर्थात ब्राह्म्यादि अष्टमातृकाभिः क्रमशः पूर्वोक्त पीठ वनदुर्गाया पीठस्य पुरा यतासीत् निरूपणं तस्मिन् पीठे तत्र पीठे एकवारं पुनः अस्य विहगावलोकनेन भवति यत् धूम् अद सर्वसिद्धिदा धूम् इति लिखित्वा पूर्वोक्त पीठे अर्थात इस दुर्गा पूजन यंत्रे तत्र जया विजया और कीर्ति प्रीति प्रमा रिद्धि इत्यादि भी नवशक्ति भी परिवृति पीठे ये अष्टशक्ति भी अंगैः हृदय शिरः शिखा कवच नेत्र अस्त्र इत्यादि भी अंगैः आयुधैश्च आयुधैः अपि आयुधात्र दिव्यां मरिशंख कृपाण खेट बाणानिति अष्टायुधा प्रोक्ता। आभिः आर्या दुर्गा भद्रा इत्यादि शक्तयः नवशक्तयः अष्टशक्तयः मातृकाभिः ब्राह्म्यादि अष्टमातृकाभिः अष्टायुधैश्च मातृभिराशेषैः क्रमशः एव दुर्गेयम्। तत्र अष्टशक्तयः का खलु आर्या दुर्गा भद्रा भद्रकाली अंबिका क्षेमा वेदगर्भा क्षेमंकरी। परिवीताः परिवृताः दुर्गांबिका ध्येया और मंडलादिकं निर्माय पीठादिकं निर्माय तस्योपरि समर्जनीय। हरिधर कृपाण सायुधाः आयुध अष्टायुधैश्च अरिः चक्रं दरः शंखः कृपाणः खड्गं खेटः खेटकः बाणः पंचबाण
धनुः त्रिशूलं पाण्डरकपालः। पाण्डरकपालः तत्र एकः अरिः दरः ग्रपाणः कीटः कीटकः बाणः धनुः शूलः। तो एवं सप्तमः भवति पाण्डरकपालः। पाण्डरकप श्वेतवर्णकपालेन अष्टाभिः अ, बाहुभिः भुजाभिः एतान् आयुधान् भगवती धारयति। एवं ध्यायन्नेव जप अर्चना इत्यादीनि सम्पादयति। जपार्चना हुतसिद्धमनोमन्त्रिणः प्रयोगविधिः विहितो जपः प्रतिदिनं निजरक्षायै शतं सहस्रं वा। तो एवं प्रतिदिनं जपम् अर्चनम् आहुतिः होमः अनेन यदि मनः मन्त्रिणः यदानीं मन्त्रसिद्धिर्भवति तत्र प्रयोगविधिः तदनन्तरं विहितपुरश्चरणस्य एव काम्येष्वधिकारः इति तन्त्रान्तरे। तो एवं मन्त्रस्य पुरश्चरणं विधाय काम्ये अपि प्रवर्तितुं शक्यते। यदि केवलम् आत्मप्रसादाय किमपि करिष्ये इति बुद्ध्या यदि मन्त्रस्य अनुष्ठानं क्रियते तर्हि तु पारमार्थिकम् एव। तत्र प्रयोगविधिः अर्थात् अविचार नित्यनैमित किं भवति काम्यप्रायश्चित्तादिषु प्रयोगः नापि स्यात्। विहितो जपः प्रतिदिनं निजरक्षायै शतं सहस्रं वा। तदनन्तरम् अस्य जपस्य अस्य मन्त्रस्य अर्थात् उत्तिष्ठ पुरुषिकिं स्वपिषि स्वयं मे समुपस्थितम् इति मन्त्रस्य प्रतिदिनम् आत्मरक्षार्थं निजरक्षायै एकशतं सहस्रं वा प्रतिदिनं जपः विहितः। तद्भवति पुरापुरुषचरणं विधाय। चतुर्लक्षपरिमितं जपं कृत्वा तदनन्तरं तस्य दशांशं हवनादिकं विधाय तदनन्तरम् अस्य मन्त्रस्य आत्मरक्षादौ अस्य मन्त्रस्य विनियोगः विधीयते। उद्दिश्य यद्येन मनुं जपेद सहस्रमयुतं वा तत्तन्मन्त्री लभ्येत चिरात् तदनुग्रहात् साध्यमपि असाध्यमपि। मंत्र सिद्धस्य किं लक्षणम् अक्लेशतः मनोरथानाम् अक्लेशतः सिद्धिः। यश्च मंत्र सिद्धिः संजातः तस्तेन बहु आयासः तेन न क्रियते। यत्किमपि मनसि एव स्फुरति तत्सर्वं सम्पाद्यते। यदा रुद्री इत्यादौ वर्तते किं यज्ञेन कल्पन्ताम् तत् यत्किमपि चमानुवाके अस्ति। चमानुवाक् इति नामधेयः। वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसृतिश्च मे यत्किमपि रुद्राभिषेकजन्यं सुकृतेन यत्किमपि सम्पादनीयं तस्य कृते कर्षणं सेवा इत्यादिकं याजनं शिलोञ्चं किमपि न करणीयं। तस्य सत्यसङ्कल्पत्वात् मन्त्रसिद्धस्य सङ्कल्पमात्रेणैव सर्वं सिद्ध्यति। अतैव प्रोक्तं मन्त्रसिद्धस्य लक्षणं मनोरथानामक्लेशतः सिद्धिः। तत्र कर्षणव्यापारादि क्लेशमन्तरेणैव मन्त्रसिद्धस्य सर्वं सिद्ध्यति। यद्यद्येन मनुं जपेत येन उद्देश्येन मनुं जपति सहस्रं जपति अयुतं 10,000 वा जपति अचिरात् तदनुग्रहात् असाध्यम् अपि लभ्येत। स्नात्वार्का विमुखः सन्नाभिः समकेऽम्भसि स्थिते स्थितौ मन्त्री अष्टोर्ध्वशतं जपेत निजवाञ्छितसिद्धये सिद्धये च लक्ष्म्यै च। स्नानादिकं कृत्वा विधिपूर्वकं स्नानं विधाय सूर्याभिमुखः सन् अभिसमके नाभिसमके नाभि दघ्ने जले नाभिपर्यन्त जले स्थित्वा मंत्री अष्टोत्तरशतवारम् अस्य यदि वाञ्छित कश्चित् कामना विशेषाय विशेषार्थम् अस्य यदि जपं कुर्यात् तवाञ्छितं फलं प्राप्नोति प्रियं लक्ष्मीं च प्राप्नोति। एवं अस्य मन्त्रसिद्धस्य काम्यप्रयोगानाम् अपि अत्र उल्लेखः जातः।
ध्यात्वा त्रिशूलहस्तां ज्वरसर्पग्रहविपत्तिजन्तूनां संस्पृश्य शिरसि जप्यात् तज्जन्योपद्रवं धृतं शमयेत। मन्त्रसिद्धस्य केवलम् आत्मनः एव उपकाराय एतत् एतन्न भवति, किन्तु परेषां परार्थम् अपि अन्येषामपि दुःखादि प्रशमयितुम् अनुग्रहादि सामर्थ्यं तस्य मन्त्रसिद्धस्य जायन्ते। तत्कथं? त्रिशूलहस्तां ज्वर सर्प ग्रह विपत्सु जंतूनां त्रिशूलहस्तां भगवतीं ध्यायेत्। भगवती स्वहस्तेन त्रिशूलं धारयति इति ध्यायन् संस्पृश्य यः ग्रहग्रस्तः, ज्वरग्रस्तः, गृहग्रस्तः, विपत्सु निपतितः तं जन्तुं शिरसि तस्य शिरः उत्तमाङ्गं संस्पृशन् यदि मन्त्रं जपेत् उग्रं किमासीत् मंत्र उत्तिष्ठ पुरुषिकिं स्वपिः वयं वै संवस्थितं यदि शक्यम अशक्यं वा तन्मे भगवति शमये स्वाहा इति मंत्रेण इति मंत्रं यदि जपति तेन तस्य तदुपद्रवं द्रुतं शमयेत। अयुतं तिलैः वनोत्थैः राजीभिर्वा हुनेत् समितिभिर्वा। तत्र तिलैः राजी इति रायी ये देशभाषायाम् उच्यते, राडा इति प्राकृतभ्रंशे उच्यते। तेन ये गौरसर्षप इति नामते। तेन एक सहस्रवारं वनराजीभिः। ये वन इत्यस्य अन्वयः राजी इत्यनेन भविष्यति, तिलैः वा भविष्यति। वने भी तिलाः भवन्ति किम्? तिलसदृशः कश्चित् वने कश्चित् काचित् औषधिः भवति। वनराजी इति तु भवति। ये सर्षपादिकं वने स्वयम् एव उत्पद्यते, तादृशी वनराजी तैः समितिभिर्वा वैकल्पिकेन समितिभिः हुनेत मायूरकीभिरचिरात्। मायूरक मयूरवृक्ष समुद्भूतया समितिभिः समिधा समित काष्ठेन यदि होमं कुर्यात् तेन अचिरात् अपस्मारादिकान् च नाशयति। अपस्मारः यत् कश्चित् रोगः अपि भवति, अपस्मारे मृगीरोग इति नामधेयः। अपरः अपस्मारः कश्चित् राक्षसः भवति। शिवं मणिजी प्रचिद्यते। अस्मि संवत्सरम्। क्वचित् पाठः चलति भवतां? जी इदानीं न चलति सम्भवतः, अत्रैव अस्मि। भवतां नटराजमूर्तिः कदाचित् अवलोकिता? जी स्वामिचरणः। भगवतः नटराजस्य पादाधः एकः असुरः वर्तते। जी अतीव खरवः, हस्तेन कर्कोटक नाम नागं हस्तेन गृह्णाति। जी स्वामिचरणः। तेन भगवन्तं परमेश्वरस्य जानुनि पादयोः स तु कर्कोटकः दशति। तस्य दंशं वञ्चनाय वञ्चयितुं भगवान् पादौ उत्थापयति। तस्य झटिति जवेन तद्भवति नृत्यं, ताण्डवनृत्यं। जी ताण्डवनृत्य तस्य असुरस्य विधानं भवति अपस्मारः। अपस्मारः साम्प्रतिकानाम् अपस्मारः भवति मृगीरोग इति नामधेयः, एपिलेप्सी। जी स्वामिचरणः। जी अपस्माराणि तीनि नाशयति। मायूरकी समितिभिः यदि उत्तिष्ठपुरुषी जपेन मंत्रेण होमं कुर्यात् तेन किं भवति? अपस्माराणां नाश। तत्र अपस्मारादिकम् इत्यनेन ये डाकिनी शाकिनी या काचन भवन्ति दुष्टग्रहाः, पूतना मारी महामारी इत्यादीनामपि प्रशमनं भवति। किन्तु एतत् सर्वं मन्त्रसिद्धस्य विषये, येन पुरा
चतुर्लक्षस्य जपः कृतम् और येन तस्य ओमादिभिः मन्त्रः साधितः तेनैव एवं विधातुं शक्यते। जी। अम्भस्य स्थितो मन्त्री इत्यनेनादौ चतुरक्षरयोगः सूचितः। तो अम्भस्य स्थितः इत्यनेन अस्मिन् चतुरक्षरयोगः क्रियते। लक्ष्म्यै चे लक्ष्मीयोगः कार्यः। ये चतुरक्षरी पुरा यदि ओम ह्रीं दुं चतुरक्षरयोगः तत्र किं भवति? चतुरक्षरयोगः। ये वनदुर्गायाः नाभिदग्ने जले स्थित्वा वनदुर्गायाः यत् अनुष्ठानं क्रियते तत्र चतुरक्षरयोगः। चतुरक्षरयोगः संभवतया चतुरक्षरयोगः अच्छा ये योगः सूचितः लक्ष्मी चेत् लक्ष्मी योगः का इदानीं यदि आरोग्यार्थं भवति तो चलो ओम जूं सः ये चतुर ओम होम जूं सः इति वा आरोग्यकामी यद्वा लक्ष्मी यदि केवलं लक्ष्मी कामनया एवं क्रियते तर्हि तत्र केवलं श्रीबीजस्य एव योगः भवति इति वार्तिककारः। ध्यात्वा त्रिशूलेति प्रतिलोमप्रयोगः एवम् अन्यत्रापि निग्रहप्रयोगः प्रतिलोमेनैव ज्ञातव्यः। भगवतीं त्रिशूलहस्तां भगवतीं ध्यात्वा दुम्बीजप्रधानेन अनुलेमेनैव क्रूरकर्म कुर्यात्। अनुलोमः ये अत्र मूले तु न लिखितं तत्र परम्परातः भगवता भाष्यकारेण यत् प्राप्तं तत् स्वशिष्याय पनुपादाचार्याय दत्तम्। अत्रापि दिङ्मात्रं वर्तते। तत्र हास्वा यमश यमश एवं प्रतिलोमः भवति। स्वाहा शमय हास्वा यमश एवं प्रतिलोमेनैव निग्रहादिकं करणीयम्। जुहुयात् द्रोहिण समिधा युक्तम्। जुहुयात् द्रोहिण समिधा जुहुयात् द्रोहिण समिधयुक्तम्। जुहुयात् द्रोहिण समिधयुक्तम् वर्तते समिधायुक्तम्। मंत्री पुनः सशृङ्गानां सर्वापदां विमुक्त्यै सर्वसमृद्ध्यै गृहशान्त्यै च। इदानीम् एकया एव गृहशान्तिः सर्वसमृद्धिः आपदां विमुक्तिः इत्यर्थं सशृङ्गानां। शृङ्गः भवति ये मूलम् उत्पाट्य तस्य उपरि कश्चित् भागः शृङ्ग इति नामधेयः भवति। तेन तेन किं कुर्यात्? द्रोहिण समिधा द्रोहिण नाम वृक्षस्य समिधामादाय द्रोहिण इत्यस्य अर्थः वटवृक्ष एव लिखितः। द्रोहिण इत्यस्य जुह्यात् द्रोहिणं तत्र जुह्यात् इति विच्छेदः कृतं। जुह्यात् रोहिण समिधायुक्तं रोहिणं वटवृक्षस्य समिधायुक्तं। वटवृक्षस्य छेदनं तु निषिद्धं वर्तते। कथं? वटवृक्षस्य छेदनं निषिद्धं। स्वयं पतितेन काष्ठेन समिधां निर्माय तेन जुह्यात्। जुह्यात् रोहिण समिधायुक्तं मंत्री पुनः सशृङ्गानां रोहिणी समिधानां सशृङ्गानां समिधायाः काष्ठस्य उपरि ये शृङ्ग इति ये किं भवति ये कश्चित् किसलयसदृशं शृङ्ग तत्र ठूठ इति देशभाषायाम् उच्यते। सशृङ्गानां
सर्वापदां विमुक्त्यैः आपत् प्रशमनार्थं समृद्धिप्राप्त्यर्थं ग्रहशान्त्यर्थं रोहिणसमिधायुक्तम् अनेन वनदुर्गामन्त्रेण होमं कुर्यात्। आर्कैः आकवृक्षस्य अर्कवृक्षस्य एकसहस्रसमितिभिः प्रतिदिनं प्रतिजुह्यात् अर्कवारम् आरभ्य रविवारम् आरभ्य प्रतिदिनं 10 दिनपर्यन्तं जुह्यात् अर्कवारम् आरभ्य प्रतिजुह्यात् मन्ये अपर रविवारपर्यन्तं 10 दिनतो अर्वाक् 10 दिनात् पूर्वमेव अर्वाक् वाञ्छितसिद्धिर्देव्याः प्रसादतो भवति। एवम् अर्घवृक्षस्य समितिभिः होमस्य ईदृशं फलं वर्तते। शुद्धैः सारैर्इधमैः त्रिदिनं वा सप्तरात्रकं वापि प्रतिशकलं प्रतिजुह्यान् मनुना निजावाञ्छितप्राप्तये मन्त्री। तो शुद्धैः सारैः विहित वृक्षाणां समितिभिः सप्तरात्रपर्यन्तं प्रतिशकलं जुह्यात् एकैकं शकलं निरमाय तेन होमं मनुना होमं कुर्यात् तेन वाञ्छितार्थं प्राप्नोति। विशिखानां 30 पुरो निधाय तीक्ष्णतैल कटुतैलेन विशिखानां 30 बाणानां बाणान् स्व अग्रतः निधाय और तीक्ष्णतैलेन यत् तीक्ष्णतैलं अत्र कटुतैलं वा भवितुं शक्नोति। तीक्ष्णतैलेन सर्षपतैलेन ये कटुतैलम् अपि तीक्ष्णतैलं सर्षपतैलेन सहस्रकम् अयुतं वा जुह्यात्। बाणान् पुरतः निधाय बाणान् 30 बाणान् पुरतः निधाय सर्षपतैलेन होमं कुर्यात्। अनेन मन्त्रेण उत्तिष्ठपुरुषिकीं स्वपिः अनेन मन्त्रेण सहस्रं दशसहस्रं वा होमं कुर्यात्। तेभ्यः तान् बाणान् यदि समरे प्रयुञ्जीत तो प्रतिसेनायाः मध्ये बाणान् प्रविश्यते ताः सम्भ्रान्ता सद्य एव धावति। सा सम्भ्रान्ता सद्य एव सा शत्रोर अनीकं शत्रोः सैन्यं भ्रान्ता दिग्भ्रान्ता भूत्वा भीता त्रस्ता पलायति। अत्र शरान् अभ्युक्ष्य पूर्ववद् जुह्यात् इति लिखितं यद्वा सम्पाततैलेन तत्र यथा अवनेजनं भवति तत्र जलं सृग्भिः तैलम् आदाय उत्तिष्ठपुरुषिकीं स्वपिः भयं मयि संवसितं यदि शक्यं शक्तं वा तन्मे भवति शमय स्वाहा एवं हुत्वा इदं न मम दुर्गा ये इदं न मम एवं प्रोक्षण्यां प्रणीतायां किञ्चित् संस्रवः यत् भवति तेन संस्रवेण बाणान् अभ्युक्ष्य पुनः सर्षपतैलेन अनेनैव मन्त्रेण सहस्रवारं यद्वा एक अर्कवारं सहस्रकं वा सहस्रवारम् एकसहस्रवारं वा पुनः भगवत्याः निमित्तम् आहुतिः दद्यात्। सम्पातिततैलेन च शरान् अभ्युक्ष्य पूर्ववद् जुह्यात्। तानदशूरो धन्वी शुद्धाचारः तत्र शुद्धाचारः कथं बाणे यथा किन्नादित्यहृदये वर्तते न वा त्रिराचं शुचिर्भूत्वा धनुरादाय वीर्यवान् यत्नेन महता वृतस्तस्य बधे भवत्। तो एवं भगवतः सकाशात् सूर्यनारायणेन यदि रविरवदन् निरीक्ष रामं तदत्प्रदायकं प्रमुदवना सुरगणं मध्ये गतो अवचः वर इति। तो तत्र शुद्ध आचमनादिकं विधाय शुद्धः भूत्वा आयत्तप्राणः एवं इहापि वनदुर्गां मन्त्रेण अपि क्षत्रियादयः शुद्धाचारः सन् शूरः धन्वी शुद्धाचारः बाणान् प्रवेशयेत् अर्थात् बाणान् सन्दध्यात्।
प्रतिसेनाया मध्ये वा धावति सद्य एव सम्भ्रान्ता। यदि प्रतिभटसेनायाः मध्ये यदि बाणान् निक्षिपेत चेत् तो सा सेना सद्य एव सम्भ्रान्ता भीता त्रस्ता धावति पलायति। भूयो गुरुं धनैरपि धान्ये परिपूजये च कारयिता। तो एतत् सर्वं क्षत्रियादिभ्यः न करणीयं, तत्र प्रमादः जातः। क्षत्रियादिभ्यः न करणीयं, किन्तु आचार्येण करणीयम्। स्वयजमानस्य विजयाय आचार्येण एवं प्रयोगः विधेयः। तस्मै आचार्याय भूयो गुरुं धनैरपि धान्यैः परिपूजये च कारयिता। कारयिता यजमान राजादयः तादृशं गुरुं धनैः धान्यैः परिपूजयेत। अष्टोत्तरशतम् यच्छिरसि प्रक्षेपेत चंड्यां सप्तशत्यां विमारणप्रयोगः वर्तते। बिन्दु तत्र सर्षपतैलेन नहीं, किन्तु सर्षपेणैव आहुतयः दीयन्ते। तत्र किं भवति? ततो देवी खमुत्पत्य सारूढा तं महासुरम् आक्रम्य कण्ठम् आक्रम्य शूलेन आक्रम्यैव कण्ठं तं शूलेनैव। ततो देवी समुत्पत्य सारूढा तं महासुरम् आक्रम्य कण्ठं किं वर्तते भवता स्मर्यते दिवाकरजी? ततो देवी समुत्पत्य सारूढा तं महासुरम् पादेनाक्रम्य पादेनाक्रम्य कण्ठं तं शूलेनैनमताडयत्। अनेन सर्षपाहुतयः हूयन्ते, तेन शत्रवः शत्रूणां सैन्यं नश्यति। अत्र वनदुर्गामन्त्रेण यदि क्रियते तर्हि तु सर्षपतैलेनैव आहुतिः दीयते। अष्टोत्तरशतजप्तं शिरसि प्रक्षेपे चिताभस्म सतो विद्दिष्टो लोकैर्देशात् देशान्तरं परिभ्रमति। अनेन वनदुर्गामन्त्रम् अष्टोत्तरशतवारं जप्त्वा यस्य कस्यापि साध्यस्य शिरसि निक्षिपति स विद्विष्टः सर्वोऽपि जनाः तं द्रुह्यते। लोकैर्देशाद्देशान्तरं परिभ्रमति। स तु निरुद्देश्यः कान्दिशीका सन् देशात् देशान्तरं तस्य भ्रमणं भवति। अर्थात् यथा उन्मत्ताः और ये कंगालादयः यथा भवन्ति तथैव तस्यापि दशा जायते। कारस्करश्च पत्रैः कारस्करः कारस्करस्य पत्रैः कारस्करस्य पत्रैः कारस्करस्य पत्रैरष्टसहस्रे निपातितैर्मरुता। कारस्कर नाम वृक्षः किं भवति इति टीकाकारेणपि भवतां पार्श्वे कश्चित् शिवं मणिजी मेदिनीकोशः यद्वा विश्वकोशः वर्तते। अस्ति स्वामीचरणार्थ। कारस्कर इत्यस्य अर्थः अनुष्यताम्। कारस्कर कारस्करः ककारः कारस्करः कारस्करः पश्यामि स कारस्करस्य पत्रैः अष्टसहस्रैर्निपातितैर्मरुता। वयं पत्राणि न चिन्त्यन्ते। कारस्करः इति तु किमपि न मिलति स्वामीचरण।
भवतां ध्वनि न याति स्वामिचरणः। स्वामिपादः भवतां ध्वनिः न श्रूयते। स्वामीचरणः भवतां ध्वनि न आयाति। ओहो इदा इदानीं श्रूयते। इदानीम् आयाति। कारस्कर इत्यस्य अर्थः अन्विष्यताम्। कारस्करवृक्षस्य कारस्करः इति मया अन्वेषितं स्वामिचरणः, तत् न मिलति। ओ कारस्करः ककारः एव न? सकार कारस्करः न मिलति स्वामिचरणः। विषवृक्षः विष विष विषतरुसुमनः तु कुचेला भवति। कुचेला यत् शोधितं कुचेला विषतिन्दुकम् अस्य पर्यायः। कारस्कर किम्पाकवृक्षः कोऽपि भवति स्वामिचरणः। निम्पाक कारस्कर नाम वृक्षः भवति। तस्य पत्राणि यदानीं वायुना स्वयं निपात्यन्ते तादृशान् 8,000 आदाय उत्तिष्ठपुरुषिकिं स्वपिशीति मन्त्रेण जुह्याति चेत् तेन रिपोः उच्चाटनं भवति। ततु भीतः पलायते। सेनां स्तम्भयितं विशतरुसुमनः सहस्रकं युज्यात् तावदभिः ततपत्रैर्मन्त्री च तां निवर्तयति। 1,000 विशतरुसुमनः यद्वा 1,000 विषवृक्षस्य कुचेलावृक्षस्य पुष्पेभ्यः जुह्यात् चेत् सः तस्य सेना तां निवर्तयति। तां सेनां स्तम्भयति। अग्रे स्तर्तुं न शक्नोति सा सेना और ततः धिया प्रत्यावर्त्य पलायते। विषतरुमयीं च शत्रोः प्रतिकृतिमसकृत् प्रतिष्ठितप्राणां छित्त्वा काकोलूकवसाक्तैः सहस्रमष्टौ च असितचतुर्दश्यां तद्गात्रैर्जुह्यादरण्यके अर्थनिशि। विषतरुमयी विषतरुः इत्यनेन विषतरुः विषतरुः कुचिला इत्यनेन विषतरुः कुचिला इत्यनेन शत्रोः प्रतिकृतिं निर्माय और तस्मिन् प्रतिकृतिम् असकृतप्रतिष्ठितः वारं वारं तस्मिन् प्रतिवारं यावद्वारं भवति तावद्वारं शत्रोः प्राणान् तस्मिन् प्रतिष्ठाप्य तस्य छेदनं कृत्वा और काक उलूक इत्येतेषां वसा भवति। येषां वसा इत्यनेन चर्वी इति देशभाषायां तेन सहस्रं छित्त्वा काकोलूकवसा तेन समित तस्य उपरि प्रविलिप्य सहस्रम् अष्टौ वा यदि आहुति कृष्णचतुर्दश्यां तद्गात्रैर्जुह्यात् तद्गात्रै ये प्रतिकृतिं यत् प्रोक्तं तस्मिन् शत्रुर्भावनां कृत्वा अरण्यके गहने अरण्यके अर्धरात्रौ यदि एवं जुह्यात् कृष्णाष्टम्यां तो तर्हि त्रिचतुर्दशी प्रयोगात् अर्वाङ् म्रियते विपुर्न संदेहः। तो 1 चतुर्दशी 2 चतुर्दशी 3 चतुर्दशी यावत् तृतीया चतुर्दशी आयाति
द्वितीया कृष्णपक्षस्य शत्रुपक्षस्य भविष्यति तदनन्तरं कृष्णपक्षस्य चतुर्दशी यावत् आयाति यावत् भवति तावत् चतुर्दशी प्रयोगात् सर्वाङ्गं म्रियते रिपुः न सन्देहः अस्य पूर्वमेव शत्रूणां मरणं भवति। स्ववसा रक्तोपैतिर्जुहियात् पक्षैर्लोकवायसयोः म्रियते रातिरमत्तस्यादुनमत्तसमित्सहस्रहोमेन उन्मत्त समित् धत्तूरवृक्षस्य समिधा एकसहस्रसमिधा होमेन स्ववसा रक्तोपैतैः स्ववसा स्वरक्त उपैतैः उलूकवायसयोः उलूकस्य और काकस्य पक्षैः यदि होमं कुर्यात् अरातिः शत्रुः मत्तः उन्मत्तः सन् म्रियते। यत्र यथा शेनयागादीनां तत्र अथर्ववेदे प्रयोगः वर्तते तद्वत् इहापि आगमशास्त्रे मारणं मोहनं वश्यं स्तम्भनम् उच्चाटनम् इत्यादीनां प्रयोगः वर्तते किन्तु येषां करणेन प्रत्यवायः भवति अत एव एतान् कृत्वा प्रायश्चित्तं विधीयते। संस्थापितानिलां तां प्रतिकृतिमुष्णोदगे विनिक्षिप्य जपेदुन्मादस्य शत्रुर्दुग्धाभिषेकतः शान्तिः। तां ये पुरा विषवृक्ष निर्मितां शत्रोः प्रतिकृतिं प्रतिष्ठित प्राणान् यदि जल वह्नौ उत्तापयेत और तदनन्तरं उष्णोदके विनिक्षिपेत तेन शत्रुः उन्मत्तः भवति और दुग्धाभिषेकतः शान्तिः। यदि तदनन्तरं दुग्धम् आदाय तेन अभिषेकं कुर्यात् तेन तस्य बाधा प्रशाम्यते। रविबिम्बगतामरुणां करयुगपरिकृप्तशूलतर्जनिकां ध्यात्वा युतं प्रजप्यान् मारयितुं सद्य एव रिपुनिवहम्। अरुणवर्णां भगवती हस्ताभ्यां त्रिशूल और तर्जनी यद्वा चक्र क्वचित तर्जनी मात्रं क्वचित चक्रमपि तर्जन्याः पर्यायः एवं रविबिम्बगताम् अरुणवर्णां भगवतीं ध्यात्वा मारयितुं सद्य एव रिपुनिवहाम् एवं भगवतीं ध्यायेत। तो सा ध्यान मारणाय भगवत्या एवं विधं ध्यानं भवति। असिकेटकरार्कसस्था क्रुद्धा मारयति सैव जपविधिना यदि जपविधिना जपादिकं कृते क्रिया कुर्यात् तर्हि खड्ग खेट इति खेटक ढाल खेटककरा अर्कस्था सूर्यमण्डलमध्यस्था भगवती जपविधिना जप्ते सति शत्रून् मारयति। सिंहस्था बाणधनुक्करा समुच्चाटयेदरी अनरीचितान् अरीन् अचिरात् शीघ्रमेव सिंहस्थिताम् और धनुर्बाणधरां यदि सूर्यमण्डले ध्यायेत तत् प्रथमे इता एव तत् अत्याहर्यते। विषतुरुसमिद्युत हतादयः करिणो रोगिणो भवन्त्यचिरात् तत्पर्णैश्च विनाशस्तेषामुच्चाटनश्च तत्पुष्पैः। सिंहस्थिता बाणधनुर्युक्ता अचिरात् अरीन् उच्चाटयेत्। विषतरुवृक्षस्य समिध्यः उदादयः करिणः रोगिणः भवन्ति। शत्रोः सेनायां सर्वेपि हस्तिनः रोगिणः जायन्ते। तत्पर्णैश्च विनाशस्तेषामुच्चाटनं च तत्पुष्पैः। वृक्षवृक्षस्य पर्णेभ्यः पत्रेभ्यः यदि हूयते तर्हि तेषां रिपोः गजबलस्य हस्तीनाम् उच्चाटनं भवति और विनाशः भी जायते। अनित्यकमसमिद्धोमात् अनित्यकसमिद्धोमात् रोगा नश्यन्ति दन्तिनामचिरात्। अनित्यकसमिद्धोमात् अनित्यक नाम
आनित्यक नाम वृक्षस्य समित आनित्यकम आनित्यकम अनुष्ठ्यताम्। शुभम जी, मणि जी, त्रिपाठी जी। जी जी स्वामीपाद स्वामी आनित्य आनित्यकम। आनि किं स्वामीचरणः पुनः आनित्यकम। आ दीर्घ अकारः नित्यक आनि कश्चित् वृक्षविशेषः भवति तस्य समितिः। अच्छा जी स्वामी जी पश्यामि स्वामी आनित्यकसमित् होमाद् रोगाः नश्यन्ति दन्तिनाम् अचिरात्। शत्रूणाम् और आत्मरक्षार्थं तत्र तु प्रोक्तं विषतरु इत्यस्य वृक्षसमितिभिः यदि एकशतवारं हुनेत् तो तर्हि शत्रुपक्षस्य करिणः हस्तिनः रोगिणः भवन्ति। और यदि तत्पर्णैः विषतरुपर्णेभ्यः होमः क्रियते तो तेषाम् उच्चाटनं भी भवति नाशश्च भवति हस्तीनां। तो आनित्यकसमिद् होमात् दन्तिनां रोगाः नश्यन्ति। तो शत्रुभिः अपि एवं ज्ञातं शत्रुभ्यः अपि एवं अभिचरितुं शक्यते। तत्प्रतीकाराय आनित्यकनां वृक्षस्य समित् होमात् रोगाः झटिति नश्यन्ति। तत्पुष्पैर्मधुराक्तैर्होमाच्च वशी भवन्ति मातङ्गाः। त्रिमधुरयुतैर् आनित्यकपत्रैर्मत्ता भवन्ति ते सद्यः रक्षाकरस्तु करिणां तज्जापितपञ्चगव्यलेपस्य। तो एवं त्रिपुष्प आनित्यकवृक्षस्य मधुराक्तैः होमेन मातङ्गाः करिणः हस्तिनः वशगाः भवन्ति। त्रिमधुरयुक्तैः आनित्यकपत्रैः मत्ते भवन्ति सद्य एव वशी भवन्ति। साक्षागरस्तु करिणा लज्जाविदपञ्चगव्यले पश्चात् आज्यतिलान्तराज्यानि करगन्धोदक गन्धो प्राप्तं न वा आनित्यकवृक्षः किम् त्रिमधुरयुक्तैः आनित्यकपत्रेभ्यः ते अर्थात् मातङ्गाः हस्तिनः मत्ता भवन्ति इति शत्रुपक्षे यदि अविचारः क्रियते। आज्यतिला राज्यानि राज्यानि आज्यं तिलं तिलानि राज्यानि आज्यानि आज्यं तिलं राजी राज्यानि राज्या इति पुरा राजी वनसर्षप इत्यादि पर्यायः भवति। राज्यानि इति इत्यक दुग्धौधनपञ्चगव्यत दुग्धोदनक्षीरपायसं पञ्चगव्यतण्डुलैः घृतेन सह प्रत्येकं सहस्र हवनं गजाश्ववर्धनकृत् द्विजभूर्वं महान्तं चित्वा निर्वेद्य पञ्चदा भूय आशाक्रमेण पञ्चायुधा विधायेषु साधुशिल्पविदा शङ्खासनन्दोरिः साङ्गकौमोदकी दिशां न पंचेति पंचगव्ये हाया जप
अत्र कामनाभेदेन दुर्गामन्त्रस्य प्रयोगाः प्रयोगाः सन्ति। केचन अवशिष्टाः तान् श्वः देश्यामः। किञ्चिदित्या षोडशकारणवस्य प्रथमः भागः दृश्यते। आनित्यकवृक्षस्य आनित्यकवृक्षः न प्राप्तः। क्यों जी पंडित जी, शिवमणि जी? जी स्वामीचरणः स्वामीचरणः अन्वेषितं किञ्चित् न प्राप्यते स्वामीचरण अन्त्यं आनित्यकवृक्षः आनित्यकवृक्षः अपरः कारस्करः इति लिखित्वा स्थाप्यतां। कदाचित् यदि मिले चेत् समयः मिले चेत् तदानीं जी जी स्वामीचरण युक्तिक्षिप्तस्य पुरन्धरी भोगप्रिया गुणोऽहं पवनितपुलय रम्भसम्भावितोऽहम् हरिजनविमुखोऽहं वैरवी कृतोऽहं चरणपरोऽहम् स्वामीपादः आनित्यक इति ए, एर्ची एर्ची की समिधा ऐसा कुछ लिखा प्राप्त हो रहा है एवं प्रतीयते। ये ऋषि देशभाषायां जी जी एर्ची इति लिखितं स्वामीचरणः। आनित्य वो कारस्करः न मिलति। तत्तु कारस्कर इति किम्पाक वृक्षः। अच्छा, किम्पाक किम्पाक किं एक भवता अस्मिन् वनौषधिवर्गे अन्विष्यते। नैव स्वामीचरणः तत्र गूगल् मध्ये पश्यामि। वनौषधिवर्गे भविष्यति। अस्य अन्ये पर्यायाः भविष्यन्ति। किम्पाकवृक्षः कारस्कर इत्यस्य किम्पाकः और आनित्यक ऐरिस्की। गणेश ग्रह नक्षत्र योगिनी राशिरूपिणीं देवी मंत्रमयीं नौमी मातृकां पीठरूपिणीम्। अस्य विमर्शः इदानीं भवति।
एतावता अस्माभिः कथितम् अस्ति ईशानः सर्वविद्यानाम् इति आदितो द्वादशभिः श्लोकैः समस्त वाच्याभेदमय समस्त वाचक पदाक्षरा भिन्न परशक्ति रूप परशिवात्मक मातृकामयीं परव्यंजनयोः कृष्णलोक वेदाश्रय एव वाक् स्थित्या लोक लौकिक वैदिक तांत्रिके इतिहास पुराण दर्शन सारभूतम आणव शांत संभवात मंत्र कोटि जननीम अकृत्रिम अहंकार परामर्शमयीं अमृतां भगवतीं वाचं व्याचष्टे। तो एतावता मंगलाचरणस्य तद्भवति यच्छ्रुतिः मंगलाचरणस्य व्याख्यानं कृतं। संप्रदायद्वयज्ञेन विमलस्त्वात्मशम्भुना क्रियते टिप्पणं सम्यग् वामकेश्वरशास्त्रगम्। संप्रदायद्वयं नाम वैदिकम् आगमिकं च। यद्वा संप्रदायद्वयज्ञेन विमलस्वात्मशम्भुना क्रियते टिप्पणं सम्यग् वामकेश्वरशास्त्रगम्। अर्थरत्नावली इत्येषाख्यातास्तु भुवनत्रये भुवनेश्वरी ते भृत्या क्रियते टिप्पणं यतः। तो प्रारीप्सितस्य शास्त्रस्य अविघ्नेन परिसमाप्त्यर्थं विशिष्टलाभाय च परमकारुणिको भगवान् लोकानुग्रहं चिकीर्षु बहुरूपाष्टकं शास्त्रं संक्षिप्य चतुस्संख्या परिमितैः ग्रन्थैः तत्सारम् उत्कर्तु काम तत्शास्त्र प्रतिपाद्यां वर्णावयवां महात्रिपुरसुंदरी वाच्याभेद मय समस्त वाचक पदाक्षरा भिन्न परशक्ति रूप परशिवात्मक मातृकामयीं स्वरव्यंजनयोः कृष्णलोक वेदाश्रयैव वाक् इति स्थित्या लौकिक वैदिक तांत्रिक इतिहास पुराण सारभूताम् आणव एत मंत्रकोटिभूतां भगवतीं वाचं व्याचष्टे। तो भगवत्याः वाङ्मयं विग्रह एव अत्र प्रामुख्येन प्राधान्येन मीमांसते। अर्थरत्नावल्यं ग्रन्थः व्याख्यायते गणेश इत्यादि पदं गणेशादिभिः पञ्चभिः पदैः सम्पद्यते तद्रूपिणी। पूर्वार्धेन मातृकायाः प्रपञ्चात्मकता कथ्यते, उत्तरार्धेन ऋजमस्याः स्वरूपम्। तो मातृकानां प्रपञ्चात्मकत्वं भवति, प्रपञ्चे व्याप्तिः भवति प्रपञ्चात्मकत्वम्, और निजमस्याः प्रपञ्चरूपेण मातृका रूपं भगवती महात्रिपुरसुन्दरी स्वयं विवरति, मातृका रूपेण स्वयं स्फुरति इति अस्य द्वितीयं रूपम्। उत्तरार्धेन एवं प्रतिपादितं। गणेशाः श्रीकण्ठादयो रुद्राः कालाग्न्यादि रुद्रपर्यन्ता भुवनाः भवन्ति। रुद्रपर्यन्तानां भुवनानां श्रीकण्ठादि 50 संख्याकाः रुद्राः भवन्ति। ये विश्वानुजिगृक्षा परा गणेशास्तथा रुद्रभुवने रुद्र श्रीकण्ठादयः 50 संख्याका भवन्ति। ते सदैव अनुष्ठात्रीणां विश्वम् अनुगृह्णातुं भगवतः परमेश्वरेण नियोजिता। ते गणेशाः तेषु केचन रुद्रावताराः सन्ति, केचन मरुद्गणाः और केचन सूर्यादयः, केचन मरुद्गणाः रुद्राश्च एवं द्विप्रकारा भवन्ति गणेशाः। यद्वा इन्द्र, अथ ये द्वितीया टीका वर्तते। गणेशाः श्रीकण्ठादयः रुद्र 50 संख्याका। अपरः गणेशस्य रूपं भवति मरुद्गणः। श्रीकण्ठो अनन्तः इति प्रपञ्चसारे लिखितं। यत् श्रुतिः सहस्राणि सहस्रशो ये रुद्रादि भूम्याम् एकागुं सहस्रयोजने वधन्वानि तरमसि इति श्रुत्या एतेषां गणेशानाम् उल्लेखः वर्तते। इत्यादि ग्रहा सूर्यादय स्वरेशः सूर्योऽयम् इत्यादि ग्रहाणां गणेश ग्रह नक्षत्राणि अश्विन्यादीनि आभ्याम् अश्वयुग् इति इत्यादि योगिन्यो ब्राह्म्यादयः वक्षतिजवरगानुक्रमयोगेन इति राशयो मेषादयः।
आद्यैर्मेषा वयो राशिः इत्यादिः। देवीं देवीं सर्गादिक्रीडापरां सर्वोत्कृष्टत्वाद् विजिगीषोमखिलव्यवहारप्रवृत्तिकां द्योतमानां स्तोतव्यां गन्तव्यां च दीव्यते क्रीडार्थत्वात्। तत् दिवु धातोः एकादश अर्थान् एकादश अर्थान् अनुसृत्य एकादशविधा अर्थात् निष्पादितः। मंत्रमयीम् अकृत्रिमाहं परामर्शमयी अहं परामर्शमयी अकृत्रिम अहं परामर्शमयी। यतोहि अकारम् आरभ्य हकारपर्यन्तेषु वर्णाक्षरेषु सर्वेषामेव मातृकाक्षराणां समाहारः जायते। आभिरेव मातृकाभिः अशेषविश्वप्रपञ्चं प्रवर्तते। अत एव मन्त्रमयीं मातृकां परावागात्मना अनाहतभट्टारक परमशिवस्वरूपां खट्त्रिंशत्तत्त्वप्रसरणहेतुभूतां परां संवित् इति अर्थः। मातृकां परमेश्वरी एवं प्रथमस्य गणेशग्रहनक्षत्र योगिनी राशिरूपिणीं देवीं मंत्रमयीं नौमि। मातृकां पीठरूपिणी मातृका पीठरूपिणी सर्वथा तु अंतरालीना अनंततत्त्वो गुणनिर्भरः शिवश्चिदानन्दघनः परमाक्षरविग्रहः। पीठरूपिणीं विश्ववैचित्र्यभित्तिभूमिम् उक्तं च स्वेच्छया स्वभित्तौ विश्वम् उन्मीलयति स्वस्मिन् स्वात्मस्वभित्तौ कलयति धरणीम् आशिवान्तं जगत्या। हंता शब्दराश्यंत पूर्णा हंता अनंतस्फुरत्ता जयति जगति सा शांकरी स्पंद शक्ति सा भवति पीठरूपिणी। अभियुक्त वचनम अपि पीठदीपदेन किं स्वेच्छा विभावितानंत जगदरश्मिवितानवत्। रश्मिवितानवत् रश्मीणां प्रसरः वितानवत् यथा भवति तत्सर्वं स्व इच्छया यया येन वा विभावितं तं संवितरूप महापीठं शिवशक्तिपदाश्रयं नौमि। तो एक महास्तंभित रूप महापीठे अनंतरे कामपूर्ण जकार जगा जकारः येषाम् अवान्तरपीठा उपपीठादिप्रसरः जगदरश्मिवितानवत् येन विभावितं तं शिवशक्तिपदाश्रयं संवित महापीठं नौमि। तत्र वागीचा वाची मा विश्वा भुवनान्यर्पिता इति रहस्यमपि नौमि विष्णोत्कृष्टत्वेन परामृशामि। नौमि विष्णोत्कृष्टत्वेन परामृशामि। यत्र नुत्या विमर्शमय्या तत्कल्पितप्रमात्रनिमज्जनेन तत्समावेशमयो भवामि इति यावत् अर्थः। तत्र नन्तृणम्य भावः उत्कृष्टत्वापकृष्टत्व तारतम्याभावः भावात् नन्तृणम्य व्यवहारः अर्थात् नौमि इति पदं यत् लौकिके अर्थे यत् नौमि इति पदं भवति अहं नमामि प्रविभावपूर्वकं साष्टाङ्गं प्रणमामि तत् अर्थः अत्र सुसङ्गतं न भवति। विष्णोत्कृष्टत्वेन परामृशामि। नौमि नमनं नाम विष्णोत्कृष्टत्वेन अर्थात् विश्वम् अतीत्य विश्वातीतं तसंविदं परामृशामि। नुत्या विमर्शमय्या नुतिः अत्र विमर्शमयी तत् कल्पितप्रमात्र पदनिमज्जनेन तत्समावेशमयो भवामि इति यावत्। अत्र मातृकास्तुतिः समावेशात्मा प्राप्यत्वेन विधेयः। मातृकास्तुतिः तस्मिन् मातृका रूप विश्वस्य उत्कृष्टत्वेन भावयामि और मातृका विश्वोत्तीर्णं स्वमहिमनि समाविशामि इत्यपि नौमि इति पदस्य अभिप्रायः। मंत्रमयी इति चिद्विकासामर्षात्मकं मंत्रवीर्यं चिद्विकासः चिद्वकास आमर्षात्मकं तत्र विमर्श प्रत्यवमर्षः भवति चिद्विकासात्मकः। चिद्विकासे सति चैत्यसङ्कोचः भवति। चैत्ये सर्वथापि चैत्य अपरामृष्टचिदि भवति सर्वविधा तद्भवति सर्वथा विकसिता चिति। तो सर्वथा विकसिता चिति एव अहमर्थः मंत्रवीर्यं तत्प्राप्तौ उपायः समावेशः। देवीं मंत्रमयीं नौमि। देवीं द्योतनादि सतत्वं विश्वभेदसारं खड्गस्फारमय अकृत्रिम पूर्णाहंता प्रकाश घन संवित्ति रूपम फलम उक्तम। अत्र विधेयोपाययोः उपायोपेय भावः संबंधः। विधेयः उपेयः अभिधानम् उपायः
इत्यविधेयोपायसम्बन्धप्रयोजनानि च अनेन सूत्रेण सूचितानि। किं च देवीमिति देवी भावदायिका दीक्षा सूचिता। देवी इति भावदायिका दीक्षा मंत्रमयी अनुष्ठानक्रमः। नवमी इति समावेशात्मा विद्यासिद्धिः। मातृकाम् इति सर्वाधिकारिता। पीठरूपिणीम् इति च पारंपर्यक्रमः। महाविभूति समुदय स्थाने नित्याषोडशी कारणवे व्याकृतृभिः व्याख्यारि तच्च अस्माभिः किञ्चित् व्याक्रियते। तत्रानन्तरं त्यक्तावलेपा मात्सर्याः स्वयमेव विष्टतो विचिन्वन्तु। तेषां पूर्वगुरुभिः पूर्वाचार्यैः यत् नित्याषोडशीकारणवग्रन्थस्य पूर्वा तेषां समये या काचन व्याख्याः उपलब्धा आसन ता एव अत्र प्रावेशिता। और तत्र तस्मिन् यत्किमपि अवलेपमात्सर्य इत्यादिकं विहाय विपश्चिताः विद्वांसः स्वयं विचिन्वन्तु अर्थात तत् स्वीकुर्वन्तु। ये आसीत् तस्य ऋजुविमर्शिनीकारस्य व्याख्या। अर्थरत्नावलीकारे पीठ इति अष्टपीठान्यपि कामरूपादि देवी कोटान्त अष्टवर्ग प्रभवानि तन्मयी मातृका। कामरूपं भवेत् पूर्वे कोल्लगिरियं तु दक्षिणे चोम्भारं पश्चिमे भागे उत्तरे चोणकं भवेत् मलयं चाग्निदिग्भागे नैऋत्याञ्चुकुलान्तकं जालन्धरं तु वायव्ये ऐशान्ये देवी कोटकं। तत्र प्रागादिदिक्षु अष्टपीठानि सन्ति। तो प्राच्यां कामी कोल्लगिरः और धनदगिरि ओड्याण आग्नेयाम जालंधरम त्रिनयनहरहि देवीकोट इत्यादि अष्टपीठानां वर्णनम् अन्यत्र तन्त्रालोकादौ वर्तते। अथवा वैकल्पिकेन ओजापूका अत्र सरैव कापूजाहु इति सिद्धान्ते वर्तते। किन्तु प्रयोगे यत्र तत्र प्रोक्तं भगवता तत्र लक्ष्मीधराचार्येण प्रयोगे तु विपरीतं भवति। प्रयोगे भवति ओजापूका ओड्याण जालंधर पूर्णगिरि कामरूप। कामस्पर्शाख्यपीठ पंचात्मिका तत्र स्पर्शनपीठः भवति ऋल्लेखाया। स्पर्शनपीठे अकारम् अंतर्गत रकार ईमकारतर वायव्य प्राणात्मकत्वात् ऋल्लेखायाः स्पर्शनपीठ इति पंचपीठ पंचकम् इति वर्तते। अष्टपीठ पक्षः तु मन्ये काश्मीरकानां भवति। ये ईशानगुरुदेव पद्धत्याम् ईशानगुरुदेव पद्धत्याम् अष्टपीठः और अन्यत्र पंचपीठाः पीठ पंचकम्। शरीरान्तः समुल्लसन्ति मातृका इति पृथिव्यप्तेजो वायु आकाशानां ब्रह्म विष्णु रुद्रेश्वर सदाशिवानां निवृत्त्यादि शान्त्यातीत कलानां ईशानादि सत्योजातान्त पंच प्राणादि समानांत प्राणानाम आत्ममनो मंत्र शिव भावदायिका दीक्षा सूचिता। आत्मनः मंत्रस्य मनसः भावदायिका एषाम् ऐक्यं ऐक्य विभावना एव दीक्षा भवति। तत्र देवी मंत्रमयीं नौमि तत्र गणेश ग्रह नक्षत्र योगिनी राशिरूपिणी देवीं मंत्रमयीं नौमि एतावता दीक्षा। और मंत्रमयीम् इत्यनेन अनुष्ठानक्रमः देवीं मंत्रमयीं नौमि इति पदेन समावेशात्मा विद्यासिद्धिः और मातृकाम् इति सर्वाधिकारिता पीठरूपिणी इति च पारंपर्यक्रमः। एवम् अत्र गणेशग्रह नक्षत्र इत्यस्य प्रथम श्लोकस्य द्विविधो अर्थः द्विप्रकारा मीमांसा वर्तते। प्रमा कालहल्लो हलोल्लोल कलनाशमकारिणीम् इत्यस्य अर्थः श्वः विचारयिष्यामि। अच्छा, काश्मीरकानां मते
सेतुबन्धे गणेशः कालरूपी विनायकः। तत्र यथा अस्माभिः क्रियते वन्दे कालविनायकः अनाद्यन्तोपराधीन स्वाधीनभुवनत्रयः जयत्यविरतो व्याप्तविश्वः कालो विनायकः। कालविनायकः काश्मीराणां ये जयत्यविरतो व्याप्तविश्वः कालो विनायकः तन्त्रराजतन्त्रस्य मङ्गलाचरणं वर्तते। यतो हि तन्त्रराजतन्त्रस्य अथवा नित्यातन्त्रस्य तत्र निगुम्भनं काश्मीरेषु अभूत्, अत एव काश्मीरकाणां मतम् अत्र एवं कालविनायक इति रूपेण गणेशः गणेशग्रह योगिन्यो वशिन्याद्या इत्याहुरिति विशेषः। तो योगिनीनाम् अत्र वशिनी कामेशिनी मोदी विमला अरुणा जैनी सर्वश्री कौने रहस्य योगिनी इत्यादीनाम् अत्र वशिन्याद्या इति योगिन्या। अत्र एवम् अवधेयं गणेशग्रह इत्यादिका 12 श्लोके आदिमतेऽपि दृश्यते। तद्व्याख्यानावसरे मनोरमाकारेण मनोरमा टीका वर्तते अस्य तन्त्रराजतन्त्रस्य सुभगानन्दनाथेन इदमुक्तम्। देवी स्तोत्र श्लोक 12 पूर्वमेव नित्या षोडशी कारणवे महात्मभिः काश्मीरिभिर्व्याख्यातत्वात् तेषां 12 श्लोकानामत्र व्याख्या सा एव लिख्यते। काश्मीरेषु महाकाश्मीरिभिः महात्मभिः नित्यषोडशी कारणवे पूर्वमेव लिखितं तेषामेव व्याख्या अत्र लिख्यते इति अर्थात अस्मिन् मनोरमा सुभगानंद मनोरमा टीकायाम् एवं लिखितं। 12 श्लोकी तो अन्यत्र तन्मतस्य अनुपन्यासात् भास्कररायेण सा व्याख्या न दृष्टा भवेत्। तो तत्र 12 श्लोकी यत् तन्त्रराजतन्त्रे वर्तते तस्य मनोरमा व्याख्यायां या व्याख्या वर्तते तद् भास्कररायेण तत् स्वटीकायां न सम्मिलिता। तो न दृष्टा भवेत्। जयरथकृत वामिकेश्वरी विवरण तो भिन्ना एव व्याख्या। अतः जयरथेन वामिकेश्वरी मतस्य यतो जयरथः अतीव दशमख्रीस्ताब्दो अभूत् भास्करराय इत्यर्वाचीनः। तो अत्र व्याख्यातपदानां तत्र अनुपलब्धेः। अत्र येषां पदानां तत्र ये व्याख्यानं वर्तते ते भास्कररायस्य ऋजुविमर्शिन्यां न उपलभ्यन्ते। तो सर्गादिक्रीडापरां सर्वोत्कृष्टत्वाद् विजिगीषु इत्यादि अधीतम्। आद्यैरीकारैः अन्तैर्मेषा। इदानीं राशीनां गणेश ग्रह नक्षत्र गणेश इति पदं व्याख्यातं। ग्रह नक्षत्र और योगिनी राशि रूपिणी योगिनीनां पदं व्याख्यातं। तत्र काश्मीरकानां मते वशिन्यादीनाम् एव योगिनीत्वं स्वीक्रियते। अत्र वशिन्यादिभ्यः अपि पूर्वतरं वशिनी इति स्थाने ककारादि अत्र अवा कामा चार्वङ्गी इति तत्तद्वर्गस्य अधिष्ठात्रीणाम् एव अत्र योगिनी इति पदेन निर्देशः वर्तते। तो अत्र मातृकां पराभागात्मना अनादये अधीतं। राशीणां मीनादि आद्यैर्मेषा भयो राशि इत्यादि स्यात्तु क्षकारस्तु मीनगः इत्यान्ता अकारम् आरभ्य क्षकारपर्यन्तं द्विद्विः कृत्वा एकैकस्य वर्णस्य भवति। प्रपञ्चसारे यत् आद्यमेषा वयो राशि स्यात् क्षकारस्तु मीनगः इत्यन्ताः राशिः इत्येनाम् इति योगिनी इति पदेन अन्यत्र योगिनीभिश्च त्वगादि धातुनाथाभिर्डाकिन्यादिभिरपि योगिनी भी इति योगिनी पदं धातुनाथानां विषये अपि वर्तते। डकार तत्र डरलकासाः इति दिग् वर्तते। इत्येवं योगिनी हृदये योगिनी पदविवरणं दृश्यते। योगिनी पदं योगिनी हृदय नाम ग्रंथि योगिनीनां धातुनाथाः अर्थात् डाकिन्यादि षण्णां योगिनी इति पदं भवति। अन्यत्र योगिनी इति पदं मातृकाक्षराणाम् अधिष्ठात्रीणां योगिनी इति संज्ञा भवति। षट्सु स्थानेषु तत्र डाकिनी रागिनी लागिनी इत्यादि देवतान्यस्तभ्यः इति प्रदर्शितम्। अस्माकं क्रमे तु गणेशग्रह नक्षत्र योगिनी इति न्यासावसरे योगिनी पद एव स्वीक्रियते। तत्र अमृतानन्दचाः अत्रापि मुद्रापटले षडैव योगिन्यः तत्र षडैव योगिनी सप्तधातूनां
तदेव योगिनी योगिनीभ्यः निर्वाहः तु न भवति। अत्र अमृतानन्दमते षण्णाम एतेषां मते याकिनी यदि सहस्रदर्पणस्था सर्वणो विश्वविदा सर्वायुधरा शुक्रसंस्था सर्वतोमुख सर्वोदरप्रीतिचिता याकिन्यं वा श्रोणि याकिनी इति सर्वेषां समाहारत्वात् षण्णामेव याकिन्यां समाहारः भवति। अतएव मुख्यत्वं षडेव योगिन्यः स्वीक्रियन्ते। दक्षिणेषु केषाञ्चित् मते षडेव योगिन्यः अर्थात् याकिनी इति न स्वीकृतम्। यदि धातुनाथाः पक्षः सत्क्रियते तर्हि सप्तधातूनां सप्तयोगिन्यः भवितव्या। तत्र डललकसः देवीभिर्द्वादशार्धः इति शिवानन्दनाथेन स्वटीकायाम् एवम् अस्य हेतुः अत्र प्रस्तुतम्। सेतुबन्धकारेण मूलं च कं च तयोः समाहारो मूलकम् प्रामाण्यङ्गत्वात् अत्वात् एकवद्भावः प्राण्यङ्गत्वात् एकवद्भावः सेतुबन्धकारेण मूलं च कंच तयोः समाहारो मूलकम् प्राण्यङ्गत्वात् एकवद्भावः मूलाधारे ब्रह्मरन्ध्रे च इत्यर्थः इति व्याख्यातम्। अत्र मूलं मृग्यम् इति यावत् योगिनी इत्यनेन योगिनी इत्यादीनां व्याख्या जाता। योगिनी राशिरूपिणी राशीनां रहस्यं किम् इति श्वः विचारयिष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघनस्वात्म परमार्थावभासिने नारायण। आचार्य चरण कमल स्वामी चरणः नारायण। प्रणम्यन्ते स्वामी चरणः।